नमस्ते प्रिय प्रेक्षकाः। अत्र त्रिग्रहयोगविषयमधीत्य एव मम चर्चा। अत्र चर्चायां त्रिग्रहयोगः एव आगच्छति। अत्र त्रिग्रहयोगे प्रधानग्रहाः चन्द्रः, कुजः, शुक्रश्च। तेषां योगः कीदृशः भवति, योगात् जातः पुमान् कीदृशः पुमान् भवति इत्येव अस्य आचार्यश्लोकात् सारावल्यां कल्याणवर्मणा कृत श्लोकात् अवगन्तुं शक्यते। अहं प्रथमतया श्लोकं पठामि, भवन्तः शृण्वन्तु। दुःशीलाय पुत्र पतिश्च स्यात् सदैव निर्दिष्टः, कुजभृगु शशिभिः सहितैः भ्रमणरुचिः शीतभीतश्च। अत्र कुजभृगु शशिभिः, कुजस्य, भार्गवस्य, शुक्रस्य, चन्द्रस्य च एतैः ग्रहेः सहितः नरः कीदृशः भवति? सः माता जाया च कुचरित्रयुक्ते भवतीति आचार्यः स्पष्टीकरोति। अत्र जातस्य नरस्य माता जाया च दुःशीलयुक्ते भवतः इत्यर्थः। पुनः सः नरः भ्रमणरुचिः भवति, सः परिभ्रमणशीलः भवति, सः सञ्चारशीलयुक्तः भवति, सः सञ्चारी भवति इत्यर्थः। पुनः सः शीतभीतश्च भवति, सः शैत्यम् असहमानश्च भवति। सः शीतारुः भवति, अतः शैत्यम् असहमानः एव वर्तते। अत्र अस्मिन् योगे, त्रिग्रहयोगे, ग्रहाणां संयोगात् सुफलानि न द्रष्टुं शक्यन्ते। दोषफलाः अस्मिन् योगे आचार्येण विशदीक्रियते। धन्यवादः।